भविष्यपुराणम् उत्तरपर्व षट्सप्ततितमोऽध्यायः। विजयश्रवणात् द्वादशी व्रत माहात्म्यवर्णनम्। श्रीकृष्णोवाच द्वादश्यास्ते विधिप्रोक्तः श्रावणेयो युधिष्ठिर सर्वपापप्रशमनः सर्वसौख्यप्रदायकः। एकादशी यदा सा स्यात् श्रवणेन समन्विता विजया सा तिथि प्रोक्ता भक्तानां विजयप्रदा। बलवान् अजितो दैत्यो बलिर्नामा महाबलः तेन देवगणाः सर्वे त्यजितासुरमन्दिरम्। ततो देवा महाविष्णुं गत्वा वचनमुचिरे त्वं गतिः सर्वदेवानां शीघ्रं कष्टात् समुद्धर। जहि दैत्यं महाबाहो बलिं बलनिषोदन। श्रुत्वा विष्णुस्तदा वाक्यं देवानां करुणोदयम्। उवाच वाक्यं कालज्ञो देवानां हितकाम्यया जाने वैरोचनीं दैत्यं बलिं त्रैलोक्यकण्टकम्। तपसा भावितात्मानं शान्तं दान्तं जितेन्द्रियं मद्भक्तं मद्गतप्राणं सत्यसन्धं महाबलं। तपसोऽन्तसुबहुना कालेनास्य भविष्यति। यदा विनयसम्पन्नं न्यास्ये कालेन केनचित् समाहृत्य प्रियं तस्य तदा दास्ये दिवौकसाम्। अदितेर्मां प्रपन्ना वै पुत्रार्थे पुत्रलोभिनी तस्यामतिहितं देवाः करिष्ये नात्र संशयः। तद्देवानां हितं सर्वे चाहितं तु सुरद्विषाम्। तद्गच्छध्वं निरुद्विग्नाः कालः कश्चित् प्रतीक्षयाम्। तद्गच्छध्वं निरुद्विग्नाः कालः कश्चित् प्रतीक्ष्यताम्। एवमुक्ता गता देवाः कार्यं विष्णोरचिन्तयत्। सा चिन्तयित्वा सुचिरं देव्या गर्भावतारणम् अदितेर्वरयामास वाञ्छितं मे भविष्यति। अथ काले बहुतिथे गते सा गर्भिणी ह्यभूत्। सुषुवे नवमे मासि पुत्रं सा वामनं हरिं। ह्रस्वपादं ह्रस्वकायं महच्चिरसमर्भकं पाणिपादोदरकृशं स्वयं नारायणं हरिं। दृष्ट्वा तो वामनं जातं यदि सा वक्तुमुद्यत निरुद्धवाक्या ह्यभवत् वक्तुं किञ्चिन्न पारितम्। एकादश्यां भाद्रपदे श्रवणेन नरोत्तम सञ्चचाल महीजाते वामने तु त्रिविक्रमे। भयं बभूव दैत्यानां देवानां तोष अभवत्। जातः कर्मादिकांस्तस्य संस्कारान् स्वयमेव हि चकार कश्यपो धीमान् प्रजापतेरनुद्यतः। आबद्धमेखलो दण्डी धृत्वा यज्ञोपवीतकम्। कुशस्वच्चोदकधरः कमण्डलो विभूषितः। बलेर्बलवतो यज्ञं जगाम बहुविस्तरम्।
दृष्ट्वा बलिमथोवाच वामनोऽभ्येत्य तत्क्षणम् अथ चाह यज्ञपते दीयतां मम मेदिनी पादत्रय प्रमाणेन पठनार्थे स्थितो ह्यसि दत्त तव मया बलिप्राह द्विजोत्तमम् तत वर्धित्वमारब्धो वामनोऽनन्तविक्रमः पादौ भूमौ प्रतिष्ठाप्य शिरसावृत्य रोदसी ताभ्यामिन्द्रादिकान् लोकान् लाट्टे ब्रह्मणपदम् न तृतीयपदं लेभे ततो नेदुर्दिवौकसः तद्दृष्ट्वा महदाश्चर्यं सिद्धादेवर्षयस्तथा साधु साध्विति देवेशं प्रशंसुर्मुदान्विताः ततो दैत्यगणान् सर्वान् जित्वा त्रिभुवनं वशी बलिमाहत्ततो गच्छ सुत्थलं स्वबलानुगः तत्र त्वमीप्सितान् भोगान् भुक्त्वा मद्बाहुपालितः अस्येन्द्रस्यावसाने तो त्वमेवेन्द्रो भविष्यसि एवमुक्तो बलिप्रायान् नमस्कृत्य नरोत्तमम् विसृज्येमं बलिं देवान् सकलान् स उवाचः स्वानि धृष्ण्यानि गच्छध्वं तिष्ठध्वं विगतज्वराः देवेनोक्ता गता देवा हृष्टा सम्पूज्य वामनम् देवकृत्वा जगत्कार्यं तत्रैवान्तर्धीमागमात् एतत् सर्वं समभवत् एकादश्यां नराधिप तेनेष्टादेवदेवस्य सर्वदा विजयातिथिः एषा वै फाल्गुने मासि पुष्येन सहिता नृप विजया प्रोच्यते सद्भिः कोटिकोटिगुणोत्तरा एकादश्यां सोपवासो रात्रौ सम्पूजयेद्धरिं रौप्ये सौवर्णपात्रे वा दारुवंशमयेऽपि वा कोण्डिकां स्थापयेत् पार्श्वे छत्रं वै पादुके तथा शुभां च वैष्णवीं यष्टिं तथा सूत्रकमण्डलो आच्छाद्य पात्रं वासोभिः फलैश्चापि सुशोभनैः मार्गच्चार्मणगन्धैश्च भक्त्या वा मृगचर्मणा तेलाढकेन वित्ताड्यः प्रस्तेन कुडवेन वा व्रीहिभिर्वाथ गोधूमैः फलैः शुक्लतिलैर्भवेत् पुष्पैर्गन्धैर्धूपदीपैः पक्वान्नैरर्चयेद्धरिं नानाविधैश्च नैवेद्यैर्भक्ष्यभोज्यैर्गुडौदनैः स्वस्ववित्तानुसारेण सहिरण्यं च कारयेत् मन्त्रे शतगुणं चैव भक्त्या लक्षगुणोत्तरं भक्तिमंश्च गुणोपेतं कोटिकोटिगुणोत्तरम् एभिर्मन्त्रपदैस्तत्र पूजयेत् गरुडध्वजम् उपहारैर्नरश्रेष्ठ शुचिर्भूत्वा समाहितः ॐ जलजोपमदेहाय जलजास्याय शङ्खिने जलराशिस्वरूपाय नमस्ते पुरुषोत्तम नमः कमलनाभाय नमस्ते जलशायिने
नमस्ते केशवानन्त वासुदेव नमोऽस्तु ते इति स्नानमन्त्रः। मलयेषु समुत्पन्नं गन्धाढ्यं सुमनोहरं मया निवेदितं तुभ्यं गृहाण परमेश्वर इति चन्दनमन्त्रः। वनस्पति समुत्पन्नं गन्धाढ्यं सुमनोहरं मया निवेदितं पुष्पं गृहाण पुरुषोत्तम इति पुष्पमन्त्रः। नमः कमल किंजल्क पीत निर्मल वाससे मनोहर वपुस्कंध धृत चक्राय शार्ङ्गिणे इति पूजा मंत्रः। मत्स्यकूर्मो वराहश्च नारसिंहश्च वामनः रामो रामश्च कृष्णश्च नामभिर्वामनायते पादाद्यैकैकाङ्गस्य पूजनं शीर्षगं ततः इति सर्वाङ्गपूजा। धूपोऽयं देवदेवेश शङ्खचक्र गदाधर अच्युतानन्त गोविन्द वासुदेव नमोऽस्तु ते इति धूपमन्त्रः। त्वमेव पृथिवी ज्योतिर्वायुराकाशमेव च त्वमेव ज्योतिषां ज्योतिर्दीपोऽयं प्रतिगृह्यताम् इति दीपमन्त्रः। अन्नं चतुर्विधं स्वादो रसैः षड्भिः समन्वितं भक्ष्यभोज्य समायुक्तं प्रसीद परमेश्वर। अन्नं प्रजापतिर्विष्णो रुद्रेन्द्र शशि भास्कराः अन्नं त्वष्टा यमोऽग्निश्च पापं हरतु मे व्ययः इति नैवेद्यमन्त्रः। जगदादिर्जगदुपमनादिर्जगदन्तकृत् जलाशयो जगद्योनिः जलाशयो जगद्योनिः प्रीयतां मे जनार्दनः इति प्रेरणमन्त्रः। अनेककर्म निर्बन्धध्वंसिनं जलशायिनं नतोऽस्मि मथुरावासं माधवं मधुसूदनं। नमो वामनरूपाय नमस्तेऽस्तु त्रिविक्रम नमस्ते मणिबन्धाय वासुदेव नमोऽस्तु ते इति नमस्कारमन्त्रः। नमो नमस्ते गोविन्द वामनेश त्रिविक्रम अघौघ संक्षयं कृत्वा सर्वकामप्रदो भव इति प्रार्थनामन्त्रः। सर्वग सर्वदेवेशः श्रीधर श्रीनिकेतनः विश्वेश्वरश्च विष्णुश्च श्रीशायी च नमो नमः इति शयनमन्त्रः। एवं सम्पूज्य यो रात्रावेकादश्यां नृपोत्तम जागरं तत्र कुर्वीत गीतवादित्र निस्वनैः या च श्रवणसंयुक्ता द्वादशी परमातिथिः तस्यां च संगमे स्नात्वा सर्वपापैः प्रमुच्यते। एवं सम्पूज्य यत्नेन प्रभाते विमले सति प्रदेयं शास्त्रविदुषे ब्राह्मणाय च मन्त्रतः। ब्राह्मणश्चापि मन्त्रेण प्रतिगृह्णीत मन्त्रवत् वामनोऽस्य प्रतिग्राही वामनाय नमो नमः। ॐ गुह्ये ॐ शिरसि ॐ पादयोः
ॐ नाभो ॐ भुजयोः ॐ सर्वाङ्गे सर्वात्मने नमः। पुष्पं फलं च नैवेद्यं सर्वमेतद् यथाविधि नरो दद्यात् उपोष्यैवम् एकादश्यां समन्त्रकम्। पूर्वोक्तविधिना प्रातर्भोजनं पुरुषदाज्यकम् पूर्वं दत्त्वा ब्राह्मणेभ्यः पश्चात् भुञ्जीत वाग्यतः। भूयो भूयोऽपि राजेन्द्र सर्वत्रैवं विधि स्मृतः। समाप्ते तु व्रते राजन् यत् पुण्यं तन्निबोध मे। चतुर्युगाणि राजेन्द्र एकसप्ततिसङ्ख्यया प्राप्य विष्णुपुरे राजन् क्रीडते कालमक्षयम्। इह गत्य भवेद्राजा प्रतिपक्षक्षयङ्करः। हस्त्यश्वरथपत्तीनां दाता भोक्ता विमत्सरी। रूपसौभाग्यसम्पन्नो दीर्घायुर्निरोजो भवेत्। पुत्रै परिवृतो जीवो जीवेच्च शरदशतम्। इत्यस्य फलमाख्यातम् एकादश्या मया तव। पूर्वमेव समाख्याता द्वादशी श्रवणान्विता। उपोष्यैकादशीं पश्चात् द्वादशीमप्युपोषयेत्। न चात्र विधिलोपः स्यात् उभयोर्देवता हरिः। एकादशी द्वादश्योरन्यत्तरस्यां श्रवणयुक्तायां श्रवणयुक्तोपवासेनैव बतद्वयसिद्धिः। एकस्मिन् व्रते पूर्वमन्यां तिथिमुपोष्य पश्चादपारयित्वैवान्योपोष्यत इति यो विधिलोपस एकदेवताकत्वेन न भवतीत्यर्थः। बुधश्रवणसंयुक्ता द्वादशी सङ्गमोदकम्। दानं दद्योदनं सत्यम् उपवासः परो विधिः। सागरेण ककुस्तेन धुन्धुमारेण गाधिना। एतैश्चान्यैश्च राजेन्द्र कृतं वै द्वादशी व्रतम्। सा द्वादशी बुधयुता श्रवणेन साकम्। स्याद्वै जयाय कथिता ऋषिभिर्नभस्ये। तामादरेण समुपोष्य नरो मरत्वम्। प्राप्नोति पार्थ अणिमादि गुणोपपन्नम्। प्राप्नोति पार्थ अणिमादि गुणोपपन्नम्। इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे विजयश्रवणद्वादशी व्रतवर्णनं नाम 670तमोऽध्यायः।